शास्तु दर्शन दायकं विदितं शुद्धम उत्कृष्टं सन्निधानं नमाम्यहम् अष्टादशं महासारं शास्तु दर्शन दायकं विदितं शुद्धम उत्कृष्टं सन्निधानं नमाम्यहम् अष्टादशं महासारं शास्तु दर्शन दायकं विदितं शुद्धम उत्कृष्टं सन्निधानं नमाम्यहम्। जय शंकासमुद्रस्य शास्तोः पीठस्य पंचः तत्त्वसोपालुकः देवा तत्त्वसोपालुकाष्टङ्कलो ऋतुव्याधिगणनाथा नमोऽस्तु प्रचेतनः क्षेत्रे सस्यगगे सस्यवायुः कुबेरगौ विश्वदेवासुमेधाच श्रद्धा भीतिसुताः शास्तोः पीठे सुसम्पन्नाः साधके सिद्धिदायकाः अकारादिशिखारान्तो ननात्मना व्यवस्थितः हरिहरपुत्रयोगपीठास्मरे नमः। सायं सायं सवाहं सशक्ति प्रतिप्रभास्रेवम् आवाहयामि स्थापयामि पूजयामि। आवाहि अष्टादशोपनिषदेवताभ्यं षोडशोपचारपूजां समर्पयामि। आवाहि अष्टादशोपनिषदानुष्ठानोपकरणे श्रीपरमेश्वरां वचने पुत्रनुशासदेवताभ्यो नमः। सायं सायं सवाहं सशक्ति प्रतिप्रभास्रेवम् आवाहयामि स्थापयामि पूजयामि। दीपावली संस्कृत आसनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीं समर्पयामि। स्नापयामि। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्धाचमनीं समर्पयामि। वस्त्रार्थं पुष्पं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेः पुरस्तात् आयुष्मकं प्रथमं च शुभ्रं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतार्थं पुष्पं समर्पयामि। नवरत्नं सिंहासनार्थं पुष्पं समर्पयामि। ईश्वरीकं सर्वभूतानां अक्षतां समर्पयामि। अक्षतां नमनां दिव्यान् सार्यान् तण्डुलान् हरिद्रामिष्टां गुणासंहारां दिव्याक्षतां समर्पयामि। ओम पप्पालयाय नमः। पादौ पूजयामि। व्याधिगोत्रे नमः। ओम पूजयामि। ओम कुशधराय नमः। जगौ पूजयामि। ओम जगन्मोहनाय नमः। ज्ञानं पूजयामि। ओम बुद्धानुवैभवाय नमः। पूरि पूजयामि। ओम खण्डेतिवेदनयाय नमः। खण्डे पूजयामि। ओम हरिहरपुत्राय नमः। पूजं पूजयामि। ओम दक्षिणामूर्तरूपकाय नमः। नाभिं पूजयामि। ओम वरदानकीर्तने नमः। उदरं पूजयामि। ओम त्रिलोकरक्षकाय नमः। वक्षस्थलं पूजयामि। ओम मणिपुरादिनिलयाय नमः। आसौ पूजयामि। ओम वासहस्ताय नमः। हस्तान् पूजयामि। ओम मंत्ररूपाय नमः। पूजं पूजयामि। ओम वज्रमालाधराय नमः। घण्टं पूजयामि। ओम सूर्यकोटि समप्रभाय नमः। मुखं पूजयामि। ओम ग्रामपालकाय नमः। मुखं पूजयामि। ओम दीक्षदन्ताय नमः। दन्तान् पूजयामि। ओम कारुण्यावतलोचनाय नमः। नेत्राणि पूजयामि। ओम रत्नकुण्डलधारिणे नमः। कर्णौ पूजयामि। ओम दास्यप्रियाय नमः। ललाटं पूजयामि। ओम शिवप्रदाय नमः। ग्रहं पूजयामि। ओम जटामकुटधारिणे नमः। तान् पूजयामि। ओम हरिहरपुत्रसात्वदेवताभ्यो नमः। सर्वाङ्गानि पूजयामि। भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्ता प्रचोदयात्। श्री परमेश्वरात्मदेवताभ्यो नमः। अदांग पूजां समर्पयामि। ఇక్కడ కూర్చున్న స్వాములు భక్తులు మాతలు అందరూ కూడా ఇప్పుడు చెప్పే మంత్రానికి మధ్యలో వచ్చే గ్యాప్ లో అందరూ మణికంఠాయ నమః చెప్పండి. ఎవరైతే మణికంఠాయ నమః చెప్తున్నారో వాళ్ళందరూ కూడా ఈ పూజ చేసిన ఫలితాన్ని పొందుతారు కాబట్టి అందరూ శ్రద్ధగా చెప్పడానికి ప్రయత్నించండి. धर्मशास्त्र महाशास्त्र ब्रह्मशास्त्र शिवात्मकः ओम मणिकण्ठाय नमः। कालशास्त्र देवशास्त्र भूतशास्त्र परात्परः ओम मणिकण्ठाय नमः। प्राणशास्त्र धातुशास्त्र रक्तशास्त्र रसात्मकः ओम मणिकण्ठाय नमः। योगशास्त्र योगिशास्त्र सिद्धशास्त्र सुंकरः ओम मणिकण्ठाय नमः। अग्निशास्त्र प्रशास्त्र चौर्यशास्त्र जयंकरः ओम मणिकण्ठाय नमः। अस्त्रशास्त्र शस्त्रशास्त्र खड्गशास्त्र जयंकरः ओम मणिकण्ठाय नमः। जगत्शास्त्र बालशास्त्र भक्तशास्त्र भवोद्भवः ओम मणिकण्ठाय नमः। गणशास्त्र गुणशास्त्र फणिशास्त्र प्रकम्पनः ओम मणिकण्ठाय नमः। कामशास्त्र क्रोधशास्त्र लोभ
पापशास्ता विमोचकः ओम मणिकंठाय नमः भावशास्ता मदशास्ता पुष्टिशास्ता विमत्सरः ओम मणिकंठाय नमः भूरिशास्ता भवशास्ता शिवशास्ता तव प्रियः ओम मणिकंठाय नमः यक्षशास्ता यमशास्ता रक्षशास्ता विदुन्तरः ओम मणिकंठाय नमः सूर्यशास्ता ग्रहशास्ता विद्याशास्ता विरागकः ओम मणिकंठाय नमः सप्त प्राण महेशाख्य हरिरात्म संभवः ओम मणिकंठाय नमः जातवेद सहस्रार सुषुम्ना मध्य मध्यकः ओम मणिकंठाय नमः यज्ञोरण्वो महत्तन्वो दिव्यशक्ति वनस्पतिः ओम मणिकंठाय नमः मोहिनी गर्भ संभूतः मोहिनी तत्व सात्विकः ओम मणिकंठाय नमः मोहिनी भाव संपूर्णः मोहिनी हृत्तनुज्जलः ओम मणिकंठाय नमः गंधर्वसिकिवाहे सगणे सत्रे सोदरः ओम मणिकंठाय नमः लक्ष्मी लालित दिव्यांगो लक्ष्मी दिक्कुञ्जलोलितः ओम मणिकंठाय नमः त्रयीमयी त्रयी स्तुत्यः त्रयी रूपस्त्रयी रैः ओम मणिकंठाय नमः त्रयी वेक्ता त्रयी भोक्ता त्रयी बिन्दुस्त्रयी निधिः ओम मणिकंठाय नमः शबरान्वेषित श्रीजः सवर्याचर गृह्यकः ओम मणिकंठाय नमः शबरसाप्रात्येति जामदग्निप्रतिष्ठितः ओम मणिकंठाय नमः वर्णपुष्कलहुस्येति वित्तेष्टप्रदो भयङ्करः ओम मणिकंठाय नमः अगमज्ञो महत्तन्वोदश्रियात्मकः परः ओम मणिकंठाय नमः ओजस्तेजोनिधिः प्राणः प्राणरहस्यवितो ओम मणिकंठाय नमः वन्दनेश्वर सन्दुत्तो वेकचेत्समाहितः ओम मणिकंठाय नमः महिषी रूपरञ्जो सच्चिदानन्दलक्षणः ओम मणिकंठाय नमः श्रीमाणिकापुरत्वं मा संसेव्य सौकेशः ओम मणिकंठाय नमः धारिमालामय श्रीभहसेतन् सुभः कविः ओम मणिकंठाय नमः श्रीवर्णे धर्मशास्त्रान्नस्तोत्र स्वदे धर्मन पूजा पाठः करोतु सस्तुरप्रियः मणिकंठाय नमः देवी भक्तो महागण्यः विष्णुप्रेसव प्रेवतेर्न सर्वविघ्नेभ्यो कृतकृत्येस्तु सर्वदा ओम मणिकंठाय नमः भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो सहस्रा प्रचोदयात् ఇంకెవరు మణికంఠ అని చెప్పండి నేనే చెప్తాను మీకు హరిహర శరీర జన్మ మర్గతనామంగమే దురస్యామః కలయితుముతం శాస్త్రా కలయితుం చిత్తమోహినీ మూర్తిః హరిశంభుస్తుతః పాయాదపాయన్మా సదా పునః హరిసపుత్రో విశ్వేశో జగదానందదాయకः విశ్వరూపరతస్థాయి కారుణ్యాయ నమోస్తుతే నమోస్తు సుప్రసన్నాయ పురుషాయ మహాత్మనే యోగానంద స్వరూపాయ మహాశాస్త్రాయ తే నమః నమో హరి సత్సాయ నమస్తే అనంతస్సాక్షిణే ఆనందరూపిణే తుభ్యం మహాశాస్త్రే నమో నమః యోగారూఢాయ నిత్యాయ యోగగమ్యాయ యోగినే योगाध्यक्षाय गूढ़ाय महाशास्त्राय ते नमः नमो हरि सत्राय नमस्ते अनंतसाक्षिणे आनंद रूपिणे दिव्यं महाशास्त्रे नमो नमः जगत् शास्त्राय प्रशास्त्राय ते नमः ओम ध्यायेर्जागृतानिरुद्धमकुटं दिव्याम्बरं ज्ञानप्रद्योतदक्षधरं प्रसन्नवदनं जानुस्तहस्तेधरं मेघश्यामलकोमलं सुरनुतं श्रीयोगभट्टाञ्चितं विज्ञानपदमप्रमेय सुषुमं श्रीभूतनादं भजे अस्यां कोमलविशास्त्रं विचित्रवासोपसारणप्रदानहस्तं बुद्धमुखकुण्डलाकिकेशहस्तारमिष्टवतं शरणं प्रपद्ये शान्तं शास्त्रचन्द्रकान्तरवणं चन्द्राभिरमानं चन्द्रार्कोपलकान्तिपुरं चन्द्राभिरमानं वीणापुस्तकमक्षसूत्रबलव्याख्यानमुद्राः करे विप्राणमहाशास्त्रं सततं भजामिवदं त्रयोक्यसम्मोहनं कलहरोज्ज्वलनीलकुण्डलं कलामुदस्यामलं कर्पूरवृताभिरामतिलकं कान्तेन्दुविभाननं श्रीदण्डानुप्रजपाससोलसत्वान् मनोद्दिक्पारुणं शत्रुमन्त्रं श्रीमहाशास्त्रं सततं भजामिवदं त्रयोक्यसम्मोहनं जम्बूमूर्तले सुमेर्चिवे माणिक्यसिंहासने मूढं विश्वमोहनं निर्ममं बन्धुपुष्पारुणं बाणे स्वासिकरासुरसन्दर्भैकराम्बोरुहरे हृत्प्राणं महाशास्त्रं सततं भजामिवदं त्रैलोक्यसम्मोहनम् ओम गुरु नमः ओम गुरु नमः प्राय गोत्रे नमः ओम नमो भगवते रुद्रकुमाराय आदिगाय हरिपुत्राय आटकाचरकोशमुदुरसार महामुदयाय हेमजाम्बूलसरोरथ सिंहासनाधिष्ठिताय वैडूर्यमण्डपक्रीडागृहाय लक्षाकृतजपा विद्युत्तुल्यगृहाय उन्मत्तचूडाग्निलोलिमाल्य वृक्षस्तम्भमणिपादकमण्डपाय वस्फुरान्मण्डितोपकर्णाय
పూర్ణాలంకార బంధుదంతి నిరీక్షితాయ సదా చిత్కోటి వాద్యాది నిరంతరాయ జయ సత్యదాతాది దేవశ్రీ సఖ్యలోకపాలకోత్తమాయ దివ్యాస్త్ర పరిసేవితాయ పూర్వచనగర్భూర శ్రీగంధ ప్రలేపితాయ విశ్వాస ప్రధాన గంధర్వ సుసేవితాయ పూర్పుష్కలోపే పార్శ్వసేవితాయ సత్యసంధాయ మాం రక్ష భక్తజనాన్ రక్ష మమ సత్వం శీఘ్రం మారయ మారయ సర్వజనమేవ సమానయ సమ్మోహాయ సదా ఆరోగ్యం కురు స్వాహా భూతనాథాయ విద్మహే వక్రాయ ధీమహి తన్నో శాస్త్ర ప్రచోదయాత్ శ్రీ పుష్కరాంబా సమేత ధర్మశాస్త్ర దేవతాభ్యో నమః అష్టోత్తర శతనామ పూజాం సమర్పయామి.